नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। रेल्यानयात्रायां भाण्डवस्तूनां भारं निःशुल्कपरिधेः उपरि वर्तते यदि एतदर्थं मूल्यं दातव्यमिति रेल्वे मन्त्री श्री अश्विनी वैभव महोदयः लोकसभायां प्रस्तौति स्म। स्कैनर द्वारा भारपरिशोधना संविधानम् आयोज्य एव अस्मिन् विषये निर्णयं करिष्यतीति च सोवदत्। वायु अनुकूलित प्रथमश्रेण्यां 70 किलो निःशुल्केन अस्योपरि 1/2 किलो भारयुक्तवस्तूनि मूल्यं दत्त्वा च लातुं शक्यते। वायु अनुकूलित द्वितीयश्रेण्यां 50 किलो सौजन्यरूपेण तस्योपरि 100 किलो भारमात्रं च शुल्कं दत्त्वा लातुं शक्यते। वायु अनुकूलित तृतीयश्रेण्यां 40 किलो भारयुक्तवस्तूनि मूल्यं दत्त्वा तस्योपरि शुल्कं दत्त्वा च लातुं शक्यते। शायिकाकक्षाविभागे 40 किलो भारयुक्तानि वस्तूनि निःशुल्केन तस्योपरि 80 किलो भारवस्तूनि मूल्यं दत्त्वा च लातुं शक्यते च। सामान्यकक्षायां 35 किलो भारयुक्तानि वस्तूनि निःशुल्करूपेण तस्योपरि 70 किलो भारयुक्तानि वस्तूनि शुल्कं दत्त्वा च लातुं शक्यते। वर्धितसुरक्षा आशङ्काहेतोः बङ्ग्लादेशराष्ट्रे राजधान्यां ढाका नगरे प्रवर्तितभारतविसाकेन्द्रं स्थगितमस्ति। भीकरवादिभ्यः सञ्जातानि तर्जनानि बङ्ग्लादेशराष्ट्रनेतॄणां प्रकोपनपराः परामर्शाः च विसाकेन्द्रस्य स्थगितस्य कारणमिति कथ्यते। अतीतदिने मध्याह्ने 2:00 विसाकेन्द्र प्रवर्तनं स्थगितम् अस्ति। अतीतबुधवारे प्रभाते केन्द्रविदेशमन्त्रालय संघः बङ्ग्लादेश भारतस्थानपतिं श्री एम रियास् हमीदुल्ला महोदयम् आहूय सुरक्षाचर्चाविषये भारतस्य आशङ्काः निवेदयति स्म। भारतराष्ट्रं विरुद्ध्य बङ्ग्लादेश भीकरवादिनः प्रचरन्तः अलीकवार्तायां भारतराष्ट्रस्य विप्रतिपत्तिं च विदेशकार्यसंघः सूचयति स्म। धन्यवादः।